हरिः ओम्। शुक्लाम्बरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनौ ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भौ करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरकरविराजितशङ्खचक्रकौमोदिकीं सरसिजां करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालये च मनिषं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमदशकं श्रीभगवन्नाम महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचादिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापरच्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वय्यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतेर्भूतेन्द्रियैस्ते वपुरिति बहु श्रूयते व्यासवाक्यम्। तत्स्वच्छत्वाद्यादच्छादितपरसु कचित् गर्भ निर्भासरूपम् तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्द पीयूष रूपे निर्लीनानेकमुक्तावळि सुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाभूस्थदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वच सत्क्लासेव भूमन्। निर्व्यापारोऽपि निष्कारणमज भजसे यात्रियामीक्षणाख्यम् तेनो बोधेति लीना प्रकृतिरसतकल्पापि कल्पादिकाले तस्यासं शुद्धमंसं कमपि तमतिरोधायकं सत्वरूपम् सत्वं धृत्वा ददासि स्वमहिमविभवा कुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रदाधारललितकला यावली केलिकारम् लावण्यैश्चैकसारम् सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मी निःशङ्कलीला निलयनममृतः सन्दोगमन्तः चिच्चित्तकानां वपुरनुकुलये मारुतागारनाथ कष्टाते सृष्टिचेष्टा बहुतर भवखेदा वघा जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मध्याभिजाने नो च
नो चेत् जीवा कथं वा मधुरतरमिदं तत्त्वपुच्छिद्रसार्थम् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्भोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानभ्यर्थान् कामानजस्रम् वितरति परमानन्दसान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं चक्रवाटी द्रुममपि लटति व्यर्थमर्धिव्रजोऽयम् कारुण्यात् काममन्यं ददति खलु परे स्वात्मतस्त्वौ विशेषात् ऐश्वर्यादिसतेऽन्ये जगति परजने स्वात्मनोऽपि स्वरस्त्वं तैयुच्छैराररमन्ति प्रतिमदमधुरे चेतनास्फीतभाग्या त्वं चात्मा रामये वेत्यतु कुलगुण गणाधारसौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनयमनं विश्वतेजोहराणां तेजःसंहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसिन्न क्वापि ते सङ्गवार्ता तद्वातागारवासिन् मुरहर भगवत् शब्दमुक्ताश्रयोऽसि इति श्रीमन्नारायणे श्रीभगवन्नाम महिमानुवर्णनम् प्रथमदशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ द्वितीयं दशकं भगवद्रूपवर्णनम् सूर्यस्पर्धि किरीटमूर्ध्वतिलक प्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलकौस्तुभम् त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्क सङ्गत गदा शङ्कारि पङ्केरुगम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरलाम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदाम् मूर्तिं तवार्चिच्छिदम् यत्रैलोक्यमयीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्टाति विष्णो विभो तत्साद् तत्तादृन्मगुदात्मकं तव वपु सम्प्राप्य सम्पन्मयी सा देवी परमौत्सुका चिरतरं नास्ते स्वभक्ते स्वपि तेनास्या बत कष्टमच्युत विभो त्वद्रूपमानोज्ञक प्रेमस्थैर्यमया दचापल बलाच्छापल्यवातोऽधभूत् लक्ष्मीस्तावकरामनीयकहुते वयं परेष्वस्तिरेत्यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावगत्तादरा एवं भूतमनोज्ञता न वसुधा निश्चन्द सन्दोगनम् त्वद्रूपं परचिद्रसायनमयं चेतोगरं शृण्वताम्
सज्जः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिच्यत्तपिसीत बाष्पविसरैरानन्दमुख्योद्भवैः एवग्भूतदया हि भक्तभीतो योगस्य योगद्वयात् कर्म ज्ञानमयात् वृषोत्तमतरो ये योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकाशात्मिका भक्तिर्निःश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ निष्कामं नियतस्वधर्मचरणं यत्कर्म योगाभिधम् तद्दूरेत्यफलं यदोपनिषदज्ञानोपलभ्यम् पुनः तत्तत्त्वतया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याश्चर्यनिर्मन्नला बोधे भक्तिपथे तवाप्युचिता कामायन्ति किं तावत् क्लिष्ट्वा तर्कपदे परं तव वपुर्ब्रह्माख्यमन्ये पुनश्चित्तार्थत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जन्नेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशन्तस्तन्पति सद्यः सिद्धिकरी जयत्यै विभो सैवास्तु मे तत्त्वतः प्रेम प्रौढि रसार्धता दुततरं वातालयाधीश्वर नार अथ द्वितीयं दशकं समाप्तं श्रीभगवद्रूपवर्णनं नाम नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते हत तृतीयं दशकं भक्तिस्वरूपवर्णनं भक्तिप्रार्थनाञ्च पठन्तो नामानि प्रमदवरसिन्धौ निपतितः स्मरन्ता रूपं ते वरद कथयन्तो गुणाकथा चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवा रसपरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरु दयाम् भवत्पादाम्बोजस्मरणरसिको नाम निवहान् अहं गायं कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न लभ्यन्तनुभृतां मदीयक्लेशौघप्रस मनदशा नाम कियती न के लोकेऽस्मिन्नन्निसमयि शोकाभिरहितः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतय भवत्पादाम्भोजस्मरणविरजो नारदमुखः चरन्ति सस्त्वैरं सततपनिर्भातपरचित् सदानन्दाद्वैत प्रसर परिमग्नाः किमपरम् भवद्भक्तिस्पीता भवतु मम सैव प्रशमये अशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्वासास्योक्तिस्तव च वचनं नैगमवचः भवन्मिथ्यारत्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वत्पुनरसात् किमप्यारूढा चेता नखिल
किमप्यारूढा चेत किल परितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिल महानन्दाद्वैतम् दिशति किमथ प्राद्यपरम् विदूय क्लेशान् मे कुरुचरणयुग्मन् धृतरसन् भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्या लोके नयनमथते पादतुलसी परिघ्राणे घ्राणम् श्रवणमपि ते चारुचरिते प्रभूतादिव्यादिप्रसवचलिते मामकरुधि त्वदीयं तद्रूपं परमरसचिद्रूपमुदीयात् उदञ्च द्रोमाञ्चो गलित बहुवर्षाश्रुनिव यदा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवस्वेयी सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरद गदभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमन किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयात् अहं तावदेव प्रहितविविधार्थप्रलपितः पुरः क्लुप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्तिव्यक्तं नतिनुतिशिषेवा विरचयन् इति तृतीयदशकं समाप्तम् भक्तस्वरूपवर्णनं नाम भक्तप्रार्थना चेति नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ द्वितीयस्कन्धपरिच्छेदम् अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनम् योगसिद्धिं च कल्यता मम कुरुष्व तावतीं कल्यते भवदुपासनैयया स्पष्टमष्टविधयोगचर्यया पुष्टया सु तव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढतादिभिर्यमैरप्लवादि नियमैश्च पाविता कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषया तथा प्रहृत्यात्महे भवदुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतः धारयेम दिशना मुहुर्मुहुः तेन भक्तिरसमन्तराद्रता मुद्वयेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं तद्वपुस्तुरुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः जायतां सकलमूर्तिमीदृशीम् उन्मिषन् मधुरता हृतात्मनां सान्द्रमोदरसरूपमां ब्रह्मरूपमयि तेव भासते तत्स्वमास्वदनरूपिणीं स्थितिं तत्समाधिमयि विश्वनायक आश्रितः पुनरतः परुच्युतौ आरभेम हि च धारणादिकम् इत्थमभ्यसन निर्भरोल्लसत् तत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरेम सुखनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मंशुमोक्षरसिकक्रमेण वा योगवश्यमनिलं षडाश्रयेत् उन्नयत्यज सुषुम्यायासनैः
लिङ्गदेहमपि सन्त्यजन्मदहलीयते त्वयि परे निराग्रगाः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करनैर्निरीयते अग्निवासरवलरक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोऽथ मकरालये यदा शेषवक्त्रदगनोष्मनार्ध्र्यते ईयते भवदुपाश्रयस्तदा वेदसः पदमथः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमूजसा तस्य च क्षितिपयो महूनिलज्जो महत्प्रकृतिसप्तकावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरादिगतिमीदृशीन् व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयानुच्चरिं तमनिले सपाहि माम् इति चतुर्दशदशकं समाप्तम् अष्टाङ्गयोगवर्णनं नाम योगसिद्धिं च नारायणाखिलगुरो भगवं नमस्ते नारायणाखिलगुरो भगवं नमस्ते अध पञ्चमं दशकम् विराट् पुरुषोत्पत्ति प्राकारवर्णनम् व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राकृतपक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् नो मृत्युः च समपूर्णा नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यधा किल परानन्दप्रकाशात्मना कालः कर्म गुणाच्च जीवनिवह विश्वं च कार्यो विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषां नैव वदन्त्यसत्त्वमविभो त्यक्योत्मनां तिष्ठतां नो चोत् किं गगनप्रसूनस्रटुसां भूयो भवेत् सम्भवः एवं च परार्धकालविगता वीक्षांसि सृक्षुत्मकां बिभ्राणे त्वयि चक्षुभे त्रिभुवनी भावाय माया स्वयं मायाधः खलु कालशक्तिरखिला दृष्टुं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्यात् सहायक्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैव परः कालादिप्रतिपोदिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजध्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहामित्योद्बोधनिष्पादकः चक्रेऽस्मिन् चक्रेऽस्मिन्न स कविकल्पबोधकमगन्तत्वं महान् कल्पसो सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणा सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिकः भूयस्तैजसतामसाविति भवन्नाद्येन सत्यात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाशस्विनः भगिनीद्राच्युतमित्रकान् विदुविधि श्रीरुद्रशारीरकान्
भूमन्मानसबुद्ध्यहं कृतिमिलच्चित्ताख्यवृत्तान्वितम् तच्चान्तःकरणो विभो तव बलात् सत्त्वां स एवासृजत् जातस्त्रैजसतो दशेन्द्रियगुणस्तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्परते शब्दो जनित्तत्फलात् शब्दाद्वोम ततः ससर्जित विभो स्पर्शन् ततो मारुतम् तस्माद्रूपमतो महोतचरसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनादाद्याध्यधर्मान्वितम् भूतग्रामिमन्मिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तदेन्द्रियगणा देवाश्च जातः पृथक् नोषे कुर्भुवनाण्डनिर्मितविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुत गुणस्तत्त्वान्यमूल्या विशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डौ व्यधाग अण्डन् तत्खलु पूर्वसृष्टललिते तिष्ठत्सहस्रं समाह निर्बिन्दन्न कृताश्चतुर्दश जगद्रूपौ विराडाह्वयम् साहस्रैः करपादमूर्धनिवहैर्निःशेष जीवात्मकः निर्भातोऽसि मरुत्पुराधिप समान्त्रायस्व सर्वामयात् अथ पञ्चमं दशकं समाप्तं विराट् पुरुषोत्पत्तिवर्णनं नाम नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ षष्ठं दशकं विराट् पुरुष विराट् देहश्च जगदात्मावर्णनम् एवं चतुर्दश जगन्मयतां गतस्य पातालमीश तव पादतलौ वदन्ति पादोर्ध्वदेशमपि देवरसातलं ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्गे तलातलमथो सुतलं च जानु किं चोरुभागयुगलौ वितलातले द्वे शोणीतलं जगनमम्बरमङ्ग नाभिवक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्व सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यनैर्निर्बद्धवपुषे भगवन् नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द चन्दांसि केशवगणास्तव केशपाशा उल्लासि चिल्लयुगलन् द्रुहिणस्य गेहम् पक्ष्मानि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽस्व युगलन् तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्टौ तारागणाक्षदशनाशमनश्च दंष्ट्रा मायाविलासहसितं स्वसितं समीरक जिह्वाजलौ वचनमीशसे कुन्तपङ्क्तिः सिद्धादयः स्वरगणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगन् तव धर्मदेव पृष्टन् तत्त्वधर्म इह देव मनःसुधां सुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिक्समुद्रनिवहस्वसनन्तु सन्ध्ये सेफः प्रजापतिरसौ वृषणौ च मित्रः श्रोणिस्थलं मृगगणाः पदयोर्नकास्ते अष्टुष्ट्रसैन्धवमुखा गमनं तु कालः
विप्रादिवर्णभवनो वदनाब्जबाहु चारूरुयुग्मचरणं करुणाम्बुदे ते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाड्यः सरित्समुदयस्तरवश्च रोमा जीयादिदो वपुरनिर्वचनीयमीश ईदृज ईदृग्जगन् ईदृग्जगन्मय वपुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहु तस्मान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्दिरोगान् अथ षष्ठं दशकं समाप्तम् विराट देहश्च जगदात्मवर्णनं नाम नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ सप्तमं दशकम् हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देवचतुर्गसात्मकजगद्रूपेण जातः पुनः तस्योऽर्थ्यं खलु सच्चलोकनिलये जातोऽसि दाता स्वयं यं शंसन्ति निरन्यगर्भमखिल त्रैलोक्य जीवात्मकम् यो भूत्स्फीतरजो विकार विकसन्नानासि सृक्षारसः सोऽयौ सोऽयौ विश्वविसर्गदत्तहृदयः सम्पश्यमानस्त्वयं बोधन् कल्वनवाप्यविश्य विषयो चिन्ता पुलस्तस्तिवान् तावत् त्वं जगतां पते तपेत्येवं हि दैवासीयसीं वाणी मे नमः शुश्रवः श्रुतिसुखां कुर्वंस्तपः प्रेरणा सोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष किमप्यनीक्षितवता वाक्यार्धमुद्यप्स्यत दिव्यौ वर्षसहस्रमात्ततपसा तेन तमाराधितः तस्मै दर्शितवानि स स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोगसात् साध्वसमुखा भावास्तु दूरं गतः सान्द्रानन्दजरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा यस्मिन्नाम चतुर्भुजा हरिमणि श्यामा वदा तद्विषग नानाभूषणरत्नदीपितदिशो राजद्विमानालयः भक्तिप्राप्त तथा विदोन्नतपदा दिव्यन्ति दिव्या जनः तत्ते दामनिरस्त सर्वसमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लतातुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतितासान्तरा त्वत्पादाम्बुजसौधभैककुतिका लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितम् भास्वत्कोटि भास्वत्कोटिलसत्किरीटकटकात् कटकाद्याकल्प दीप्राकृति श्रीवत्साङ्कितमास कौस्तुभमणिच्छायारुणं कारणम्
विश्वेशान्तव रूपमैक्षत विधिस्तत्ते विभे भातु मे कालाम्बोदकलाय कोमलरुचि चक्रेण चक्रं दिशा आवृण्वानमुदारमन्दहसितः सन्दः प्रसन्नाननम् राजत्वम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुसृष्टिकरो वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृतसम्भ्रमः कमलभूस्त्वत्पादपादो गृहे हर्षावेशवशौ वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्त्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैतभवत्स्वरूप परमित्यातस्तन् त्वां भजे आताम्रे चरणे विनम्रमधतम् हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधि विदिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरान् तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन्नुल्लासयोल्लाघताम् इति श्रीमन्नारायणे ये सप्तमं दशकं समाप्तम् विरा विराट हिरण्यगर्भोत्पत्तिवर्णनं नाम नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ अष्टमं दशकं प्रलयवर्णनं प्रलयवर्णनं जगत्सृष्टिप्राकारवर्णनं च एवं तावत् प्राकृतपक्षयान्ते ब्राह्मे कल्पे यादिमे लब्धजन्म ब्रह्मा भूयस्तत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्भगुतो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमावुरतोऽस्य रात्रिम् अस्मादृशां पुनरहुर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषां तु प्रबोधन समास्ति तदापि सृष्टिः पञ्चाशदब्धमधुना स्वययोद्धरूपम् एकं परार्धमतिवृत्य हि वर्तते सौ तत्रान्त्यरात्रजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दीनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति चक्षटरं समीयुयुः तदेदमेकार्णवमास विश्वम् तनैव वेशे पनिराजशेषे जलैकशेषे भुवनेश्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिप्रलयावसाने प्रबोधयोत्यादितथा किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिः प्रजेन तत्राखिल जीवधाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथम प्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भसायिन्
विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु दधात दृष्टिम् तत्तत्तस्वधीयादयिनाभिरन्द्रात् उदं किञ्चन दिव्यपद्मम् निलीननिश्शेषपथार्थमाला संक्षेपरूपं मुकुलायमानम् तदेतदम्बोरुहकुड्मलं ते कलेबरात्तोयपथे प्ररूढम् बहिर्निरीतं परितुष्परद्भिः स्वधामभिर्ध्वां तमलन्यकृन्तत् सम्पुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासि स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपादकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमामरोगरासिन् निरुन्दिवातालयवास विष्णो इति श्रीमन्नारायणेति प्रलयवर्णनं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ नवमं दशकं जगत्सृष्टिवर्णनम् स्थितः स कमलोद्भवस्तव इनाभिपङ्केरुगे कुतस्त्विदिदमम्बुदावुदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृत्ताननग चतुर्वदनतामगाद्विकसदष्टदृष्ट्यम्बुजाम् महार्णवविपूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनन्तु नालोकयन् क एष कमलोदरे महति निस्सहायोऽख्यहम् कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः सकलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोगनं तु कलेवरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषन्न एकाग्रदीः समाधिबलमाधदे भवदनुग्रहैकग्रही सतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः सकलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव गिरूपमन्त्रदृशा व्यथष्ट परितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयुन् मणिस्फुरितमेकलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं गलतलोल्लसकौस्तुभम् वपुस्तदै भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शित प्रचुर वैभव श्रीपते हरे जय जय प्रभो पदमुपेचि दृष्ट्वा दृशो कुरुष्व दियवामासु मे भुवन निर्मितौ कर्मठाम् इति द्रुहिण वर्णित स्वगुणभङ्गिमा पाहि माम् लभस्व भुवनत्रयीरचन दक्षतामक्षताम् गृहाणमदनुग्रहं कुरुत तपश्च भूयो विदे भवत्वखिलसाधनीमय च भक्तिरत्युत्कटे च्युतीर्य गिरिमाधदा मुदितचेतसौ वेधसम्
శతం కృత తపస్తతః సకలు దివ్య సంవత్సరాన్ అవాప్య చ తపోబలం మతిబలం చ పూర్వాధికం ఉదీక్ష్య కిల కంపితం పయసి పంకజం వాయునా భవద్బల విజృంభిత పవన పాదసి పీతవాన్ తవైవ కృపయా పునః సరసిజేన తేనైవ స ప్రకల్ప్య భువనత్రయీం ప్రవవృతే ప్రజా నిర్మితో తదావిద కృపాభరో గురుమరుత్పురాధీశ్వర త్వమాతు పరిపాగి మాం గురుదయోక్షితైరీక్షితైః इति नवमं दशकं समाप्तं जगत्सृष् जग जगत्सृष्टिवर्णनं नाम नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धित फलोध भवत्प्रसादात् अम्बोजयो निरस्तुजत किल जीवदेगान् स्नास्तूनि भूरुपमयानि तथा तिरश्चाम् जातिर्मनुष्य निवहानपि देवभेदान् विद्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविदां ससृष्ट्या सृष्ट्वा उत्तामतामसपदार्थविधानदूनग तेने त्वदीयचरणौ स्मरणौ विशुद्ध्यै तावः ससज्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन युज्यमाना त्वत्पादभक्तिरसका जगृहुर्नवानिं तावत् प्रकोपमुदितं प्रतिरुन्दतोऽस्य भ्रूमध्यतो जनिमृढो भवदेकदेशः नामानि मे कुरु पदानि च हापिरिं चेत्यादौ रुरोध किल तेन सरुद्रनाम एकादशाह्वयतया च विभिन्नरूपं रुद्रौ विधाय दयिता वनिता च दत्त्वा तावं त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरं तं रुद्राभिसृष्टभयदाकृतिरुद्र सङ्गः सम्पूर्णमानभुवनत्रयभीतचेता मामा प्रजाः सृजतपश्चदमङ्गलायेत्यातस्तत्र कमलभूर्भवतीरितात्मा तस्यादसर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरः क्रतुमुनिः पुलः पुलस्त्यः अङ्गाजजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानपि सृजन्नथ कर्तमं च वाणिं विदाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणात् चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृत्तिम् अप्रापृम्भंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमधदेगमजो विबध्य स्त्रीं पुंसभावमवजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरिन्दिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तं
नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ एकादशं दशकम् हिरण्यकशिपुरण्योत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय वैकुण्ठलोकम् प्रपेदिरे मारुतमन्दिरे स मनोज्ञनैः श्रेयसनकाननर्जै अनेकवापी मणिमन्दिरैश्च अनोपमन्तन् भवतो निकेतन् मुनीश्वराः प्रापुरतीतकक्ष्या भवद्यदृक्षून् भवनौ विवृक्षून् ध्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचित वैकुण्ठलोकानुचितप्रचेष्टौ कष्टो युवान् दैत्यगतिं भजेतम् इति प्रसप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्मिति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्षा खगेश्वरां सार्पितचारुबाहु आनन्दयं स्थानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रात् अनन्यनाथा पार्षदौ तौ सम्भ्रमयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात्तकृपं न्यगाधि त्वदीयभृत्या वधकास्यपातौ तुरारिवीरा उदितौ द्यौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कसिभुक् किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकन् दृशान्यरुन्धां निजवासनाम्धौ तयोर्हिरण्याक्षमहासुरेन्द्रः रणाय धावन्नवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्वाद् विनदङ्गदावान् ततो जलेशा सदुसम्भवं तं निशम्य बभ्रामगवेशयं स्वाम् भक्तैकदृश्यः सकृपानिधे त्वं निरुन्दिरोगान् मरुदालये स इति श्रीमन्नारायणेति इति एकादशं दशकं समाप्तम् हिरण्यकशिपुरण्याक्षोत्पत्तिवर्णनं नाम नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ द्वादशं दशकम् वराहावतारवर्णनम् भूमुद्धरणवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलग दृष्ट्वा महीमसमये सलिले निमग्नान् स्रष्टारमापसरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टप्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभू अम्भोरुहाक्ष तव पादयुगौ व्यजन्ति आहा विभो जलमघन्य पिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं चरणैयतोऽस्य नासापुटात् समभवत् शिशुकोलरूपी अङ्गुष्टमात्र वपुरुत्पतितः पुरस्तात्
भूयोत कुम्भिसदृशः समजृम्भतास्त्वम् अप्रे तथाविधमुदीक्ष्य भवन्तुमुच्चैः विस्मेरतां विधिरघात् सहसूनिभिस्त्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्धितघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणत्य भूयः तोयासयो विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरगोनः तूर्णप्रधीर्न जलधः परिघूर्णदक्ष्णा स्तोत्रन्मुनीन् शिशरयन्वव ఎన్నవతేరిదత్వం హంతర్జలం తదను సంకులనక్రచక్రం భ్రామ్యత్తిమింగిలం కులం కలుషోర్మిమాలం ఆవిశ్య భీషణరవేణ రసాతలస్తాన్ ఆకంపయన్ వసుమతీ మగవేషయస్త్వం दृष्ट्वा तदैत्यहतकेन रसातलं ते संवेशितां झटिति कूटकिटीर्विभो त्वम् आपातुकानविगणय्य सुरारिखेटान् दंष्ट्रां कुरेण वसुधा मददात्सलीलम् अभ्युद्धरन्नधरान् दशनाग्रलग्र मुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूतघोरसलिलाज्जलधेरुदं क्रीडावरागवपुरीश्वरपायिरोगात् इति श्रीमन्नारायणेति द्वादशदशकं समाप्तम् वरहावतारवर्णनं नाम भूमुद्धरणवर्णनं च नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ त्रयोदशं दशकं हिरण्याक्षवथवर्णनम् हिरण्याक्षं तावत् वरद भवद्वेषण परम् चरन्तं सावर्ते पयसि सिजजङ्घा परिमिते भवद्भक्तो घत्वा कपटपटुधीर्नारदमुनिः तनैरुचेनन्दन् तनुजमपि निन्दं स्तव बलम् समायावि विष्णुर्हरति भवदीया वसुमती प्रभो कष्टं कष्टं किमिदमिति तेनापि गदितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपदः भवन्तं सम्प्रापद्धरणीधरमुद्यन्त मुदकात् अहो अरण्योयो अहो अरण्योऽयं मृग इति हसन्तं बहुतरै दुरुक्त्वैर्विद्यं तन्दिति सुतमवर्ज्याय भगवन् महीं दृष्ट्वा द्रंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुक्ता मृदविधौ गदापानौ दैत्यै त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् कटकठरवोत्कुष्ठवियत रणालोकौत्सुख्यान् सुरसङ्गे श्रुतममुं निरुन्ध्या सन्ध्यात प्रथममिति दात्रा जगदिशे गदोन्मर्दे तस्मिंस्तव खलु गदायां दितिभुवः
गदाघातात् भूमौ झटिति पतितायामहवो मृदुस्मेरास्यस्त्वन् धनुजकुलनिर्मूलनजनम् महाचक्रं स्मृत्वा करमुविदधानोरुरुचिषे ततःस्थूलङ्कालप्रतिमरुषदैत्यै विसृजति त्वयि दत्तत्ते करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्वा सकलु वितु त्वां समतनोत् गलन्माये मायेस्त्वयिखिल जगन्मोहनकरी भवच्चक्रज्योतिष्कनलवनिपातेन विदुते ततो मायाचक्रे विततघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्कुष्ठेन श्रवणपदमूले निरवधीः महाकायस्थोऽयं तव चरणपातप्रमथितः गलत्रक्तावक्त्रादृशिभिः श्लाघित हतिः तदा त्वामुद्दामप्रमदभरविद्योतिहृदया मुनीन्द्राः सान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणचक्षुषि घृतम् चतुर्होतारोऽघ्रौ सृगपि वदने चोदरयिडा ग्रहाजिह्वायां ते परपुरुषकर्णे च चमसः विपो सोमो वीर्यो वरद गणदेशेऽप्युपसदः मुनीन्द्रैरत्यादिस्तवनमुखरैर्मोदित मनाः महीयस्वामूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसविकारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति त्रयोदशदशकं समाप्तम् हिरण्याक्षवदवर्णनं नाम नारायणाखिलगुरो न भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ चतुर्दशं दशकं कपिलोपाख्यानं च समनुस्फुरतावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्म निजमन्तरमन्तराय चरितं ते कथयन् सुकन्निनाय समये खलु तत्र कर्धमाख्यः गृहणच्छाय भवस्तदीयवाच द्रुतसर्गरसो निसर्गरम्यम् भगवंस्तामयुतं समाश्रिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलि सरोजपाणिपद्मम् हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरशे स्म कर्धमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुः महिष्या गुणवत्या सुतया च देवहूत्या भवदीर्यतनारदोपदिष्टः समगात्कर्धममागधि प्रतीक्षम् मनुनोपहृतान् च देवहूतिं तरुणीरत्नमवाप्य कर्धमोऽसौ भवदच्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादम् स्वपुनः स्वदुपासनप्रभावात्
दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यवहरद्देवपतेषु देवहूत्य शतवर्षमदव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयासनसमुज्झतोऽपि कान्ताहितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरताया मददेव देवहूत्या कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्या वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशङ्गनन्ये कपिलात्मक वायुमन्दिरे स त्वरितं त्वं परिपाहि मां गदोगात् इति श्रीमन्नारायणेति कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ पञ्चदशं दशकं कपिलोपदेशः मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृतधुपरन्धे भक्तियोगस्तु शक्तिम् महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै प्रकृतिमहदहङ्कारश्च मात्राच्च भूतान्यपि हृदपि दसाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगादि प्रकृतिगणगुणौघैर्नार्ज्यते पूरुषोऽयम् यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै नगादि विमलमतिरूपात्तैरासनात्मैर्मदङ्गम् गरुडसमधिरूढं दिव्यभूषा युधाङ्कम् रुचितुलिततमालं शीलयोतानुवेलम् कपिलतनुरिति त्वं देवहूत्यै नगादि मम गुण मम गुणगणलीला कर्णनैः कीर्तनाजय मयि सुरसरि महिषुरसरिदोघप्रत्यचित्तान् वृत्तिः भवति परमभक्ति सागिमुक्तोर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै नगादि अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बम् प्रतिदिनमनुपुष्टन् श्रीजितो बाललाली विशति हि गृहसक्तो यातनामय्य भक्तः कपिलतनुरिति त्वं देवहूत्यै नगादि युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्यं बाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादि दैत्यं सहस्रकवचं कवचैः परीतम् पितृसुरगणयाजी धार्मिको यो गृहस्था स च निपतति काले दक्षिणात्वोपगामी भगिनीतमकामं कर्म तु पदार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादि इति सुविदितवेद्यां देवगे देवहूतिं कृतिनुतिमनुगृह्य
त्वं गतो योगि संघैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्राबुदीत्याम् परमकिमु बहुक्या त्वत्पदाम्भोज भक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं त्वद्विधूयमयान्मे गुरुपवनपुरेश त्वय्युपादत्स्व भक्तिम् इति पञ्चमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ षष्ठं दशकम् नरनारायणावतार वर्णनम्। अथ षोडशं दशकम् नरनारायणावतारवर्णनम् दक्षयागवर्णनम् च। दक्षो विरिञ्चितनयोधमनोस्तनूजाम् लब्ध्वा प्रसूतिमिह षोडशचापकन्या। धर्मे त्रयोदश ददौ पितृषु स्वदां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हृधर्म गृहिणी शुशुवे भवन्तं नारायणं नरसकं महितानुभावम् यज्जन्मनि प्रमुदिता कृततूर्यघोषा पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरोगा। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यै पर्याय निर्मिततमः समरो भवन्तौ शिष्टैककङ्कटमुन्यहन्तां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वन्वातृमान् भदरिकाश्रममध्यवासी शक्रोधते समतपो बलनिस्सहात्मा दिव्याङ्गना परिवृत प्रजिगायमारम् कामो वसन्तमलया निलबन्धुशाली कान्ताकटाक्ष विशिखिरैर्विकसद्विलासै विद्यन् मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगते मृदुवाच भाजा भीत्यालमङ्गज वसन्त सुराङ्गनाव मन्मानसं द्विह जुगध्वमिति ब्रुवानग त्वौ विस्मयेन परितस्तुवतामतेषां प्रादर्शयस्व परिचारककातराक्षि सम्मोहनाय मिलिता मदनादयस्ते त्वद्वासिका परिमलैः किल मोगमापु दत्तान् त्वया च जगृहुस्त्रपयेव सर्वस्वर्वासि गर्वशमनी पुनरुर्वशीं ताम् दृष्टोर्वर्तीं तव कदां च निशम्य चक्रक पर्याकुलो जनिभवन्महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोदको वरद कृष्णतनुस्त्वमेव दक्षस्तु दातुरतिलालनया रजोऽन्तो दक्षस्तु दातुरतिलालनया रजोऽन्धः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् य न व्यरुन्धस
तनुमेव शर्वम् यज्ञे च वैरपि शुने स्वसुतां व्यमानीत् क्रुद्धेशमर्दितमखः स तु कृत्तशीर्षक देवप्रसादितहरादलब्धजीवग त्वत्पूरितक्रतुवरः पुनरापसान्ते सत्वं प्रशान्तिकरपागिमरुत्परे स अथ षोडशं दशकं समाप्तम् नरनारायणावतारवर्णनं नाम दक्षयागवर्णनं चेति नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ सप्तदशं दशकम् ध्रुवचरितवर्णनम् उत्तान उत्तानपादनृपतेर्मननुनन्दनस्य जाया बभूव सुरुचिर्नतरामभीष्टा अन्या सुनीतिरिति वर्तुरनादृता सा त्वामेव नित्यमगतः शरणं गताभूत् अङ्के पितुः सुरुचिपुत्रकमुत्तमं तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोदिरोक्यन् आचिक्षिपेत्किलस्य सुस्तुतरां सुहृत्या दुस्यं त्यजा खलु भवध्वमुकुरैरसूया त्वन्मोहिते पितरि पश्यति दारवस्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बां सापि स्वकर्मगति संतरणाय पुंसाम् त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्ट नारद निवेदित मन्त्रमार्गस्त्वामारराध तपसा मधुना मधुकाननां ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसांस्थितचित्तवृत्तौ बालस्त्वदर्पितमनः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुच्छ्वसिते दिगन्ते देवार्दितस्त्वमुदयत्करुणार्द्रचेताः त्वद्रूपछिद्रसनिलीनमथे पुरस्तात् आविर्भूविध विभो गरुडाधिरूढः त्वद्वर्षणप्रमदभारततरङ्गितं तन् दृग्वामिमग्नमिव रूपरसायने ते तुष्टूषमानमवगम्य कपोलदेशे संस्पृष्टवानसि धरेण तथादरेण तावद्विबोधविमलं प्रणुवं तमेनम् आभाषदास्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्त्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्यूचिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरन् भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देव निगते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्वा शान्त्या प्रसन्नहृदया धनदादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्मगात्मा अन्ते भवत्पुरुषनीतविमानयातः मात्रा समन् ध्रुवपदे मुदितोऽयमास्ते एवं सभृत्य जनपालनलोलधिस्त्वं वातालयाधिपनिरुन्धि ममामयोगान् इति
श्रीमन्नारायणीये शुभचरितवर्णनं नाम सप्तमदशकं समाप्तम्। नारायणाखिलगुरो भगवन् नमस्ते। नारायणाखिलगुरो भगवन् नमस्ते। अथ अष्टादशवर्णनम्। ऋतुचरितवर्णनम्। अथ अष्टादशदशकम्। जातस्य ध्रुवकुल एव तुङ्गकीर्ते अङ्गस्युगजनिसुतः सवेन नाम तत्तोषव्यदितमतिः स राजवर्यः त्वत्पादे निहितमनावनौ गतोऽभूत्। पापोऽपि क्षितितलापालनाय वेनः पौराज्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययौ न्यरोत्सीत् सम्प्राप्ते हितकदनाय तापसौखे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नो शलभदशामनायि वेनः तन्नाशाखलजनभिर्मुखैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे यक्ताघे परिमथिता धदोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातहृदिरिति तापसोपदिष्टैः सूताढ्यैः परिणुत भावि भूरिवीर्यः वेनार्त्या कबलित सम्पदन् धरित्रीम् आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवाढ्यैः समुचितचारुभाजनेषु अन्नाधीन्यभिलषतानि यानि तानि स्वच्छन्दं सुरभितनु मधुदुहस्त्वम् आत्मानै यजति मखैस्त्वयि तृप्तामन् आरब्धे सततमवाजिमेधयागे स्पर्धाणुः सतमकयेत्यनीचवेषग कृत्वां स्वन्तवतनयात् पराजितो भूत् देवेन्द्रन् मुहुरिति वाजिनं हरं तं बन्धौतं मुनिवरमण्डले जुगूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वन्मधुरिपुमैक्षथा स्वयस्त्वं तद्दत्तौ वरमुपलभ्य भक्तिमेकां गङ्गां ते विहितपथः कदापि देवग सन्त्रस्तं मुनिनिवहं पिता निशंसन् ऐक्षिष्टाः सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं ददानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरी सत्वरं मे रोगौघं प्रसमैवातके गवासिन् इति अष्टादशं दशकं समाप्तम्। मृदुचरितवर्णनं नाम नारायणाखिलगुरो भगवन् नमस्ते। नारायणाखिलगुरो भगवन् नमस्ते। अथ एकोनविंशदशकं प्राचेतुषु पदानुवर्णनम्। पृदोस्तु नप्ता पृदुधर्मकर्मटः प्राचीनपर्युर्युवतौ स तद्रुतौ प्रचेतसो नाम सुचेतसस्तु तान् अजीजनत्वत्करुणां पुरानिव पितृसृक्षा निरतस्य शासनात्
भवत्तपस्याभिरतादसापि ते पयोनिधिं पश्चिममेत्य तत्कट् सरोवरं सन्द्रदुषर्मनोहरं तदा भवत्तीर्थमिदं समागतः भवो भव भव भवो भवत्वेव कदर्शनादृत प्रकाशमासाद्य पुरप्रचेतसाम् उपाधिसद्भतमस्तवस्तवं स्तवं जपन्तस्तममीजलान्तरे भवं तमाशे विशतायुतं समाः भवत्सुखास्वादरसादमीश्वयान् बभूव कालो ध्रुववन्नशीघ्रता तपोभिरेषामतिमात्रवर्तिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मतां ययौ कृपाबलेनैव पुरः प्रचेतसः प्रकाशमागा पतगेन्द्रवाहनः विराजिचक्रादिवरायुधां तुभिः भुजाभिरष्टाभिरुदं चितद्युतिः प्रचेतसां तावददया च तामपि त्वमेव कारुण्यभराध्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुचिश्च कामदा अवाप्यकान्ता तनयामगीरुगां तया रमध्वन्दसलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाक्षम् मां प्रयास्यदेति न्यगदो मुदेवतान् ततश्च ते भूतल ततश्च ते भूतलरोदिनस्तरून् हृदादहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तदा विदत् त्वमीसवातालयनाद पाहि माम् इति श्रीमन्नारायणेति प्राचेतसकदानुवर्णनं नाम एकोविंशतिदशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ पञ्चमस्कन्धपरिच्छेदम् इति श्रीमन्नारायणीयम् द्वाविंशतितं दशकम् वृषभयोगीश्वरचरितवर्णनम् प्रियव्रतस्य प्रियपुत्रभूतात् आदाग्निद्रराजादितो हिनाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्टे कृतयज्ञकर्मा अभिष्टुतस्तस्त्रमुनीश्वरैस्त्वं राज्ञं स्वतुल्यं सुतमध्यमानः स्वयं जनिष्येऽहमिति ब्रुवानः तिरोधदा बर्हिषि विश्वमूर्ते नाभिप्रियाया मदमेरुदेव्यां त्वमंशतो भूरुषभाभिधानः आलोकसामान्यगुणप्रभाव प्रभाविता शेषजन
प्रमोदः त्वयि त्रिलोकी भृतिराज्यभारम् निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन् निषेवि गतः किलानन्दपदं पदं ते इन्द्रस्त्वदुत्कर्षकृतादमर्षा स्ववर्षणास्मिन् जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या सवर्षमेनद्य ददास्तु वर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अदोद्वगन्नात्मरताशयोऽपि अजीजनस्तत्र सतन्तनूजान् येषां क्षितीशो भरतोऽग्रजन्म न वा भवन् योगिवरा नवन्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वसीतिस्तव शेषपुत्रा तपोबलात् भूसुरभूयमीयु उक्त्वा सुतेभ्योऽध मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिमाम् अदा जडोन्मत्तपिशाचर्याम् परात्मभूतोऽपि परोपदेशम् कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्वाम् महीमहीनात्मरसाभिलीनः इति द्वादशं दशकं समाप्तम् सयुवृतो गोमृगकाकचर्यम् चिरं चरण्याप्यपरं स्वरूपम् दवारुताङ्घकुटकाचले त्वम् तापान् ममापाकुर्वातनाद इति श्रीमन्नारायणीये वृषभयोगीश्वरचरितवर्णनं नाम द्वादशविंशतिचरित समाप्तम् अथ अथ जम् जम्बूद्वीपादिषु जम्बूद्वीपादिशो भगवदुपासन प्राकारवर्णनम् मध्योद्भवे भुव इल मृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्र भाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्कर्षणात्मकमधीश्वरशं चरे त्वाम् भद्रास्वनामकयिलावृतपूर्ववर्षे भद्रोस्त्रवोभिर्ऋषिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देवहयशीर्षतनुं भवन्तुम् ध्यायामि दक्षिणगते हरिवर्षवर्षे पुरुषे व्यमानम् उत्तुङ्गशान्तधवलाकृतिमेकसुत्ता ज्ञानप्रदम् नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतेश्च निषेव्यमानम् तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्ये ह्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमानम्
भक्तैकवत्सलममत्सरहृत्सुभान्तम् मत्स्याकृतिम् भुवननाद भजे भवन्तम् वर्षं हिरण्मयसमाह्वयमौत्तरागम् आसीनमद्रिद्रुधिकर्मठकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् तं त्वां भजामि भगवन् परिचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रिययादरण्या संसेवितो महितमन्त्रनुतिभिः प्रभेदै दंष्ट्राग्रगृष्टगणपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवरागमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यै त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षि नारायणो नरसखः परिपाहि भूमन् प्लाक्षेर्करूपमहिषाल्मलयिन्दुरूपम् द्वीपे भजन्ति कुसनामनिवग्निरूपम् क्रौञ्चेऽम्बुरूपमदवायुमयम् च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्निलोक सर्वे ध्रुवाणि प्रकरैर्ग्रहे च तुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महुता महतामुपास्यः सन्ध्यासुरुन्धि मम सिन्धुसायिन् पातालमूलभुवि शेषतनुं भवन्तम् लोलैककुण्डलविराजितसहस्रशीर्षम् नीलाम्बरम् धृतगलं भुजगाङ्गनाभि दुष्टं भजे हरगदान् गुरुगेहनाद इति श्रीमन्नारायणीये एकविंशतितमं दशकं समाप्तम् जम्बूद्वीपादिशो दिशात् भगवदुपासन प्राकारवन्नन नाम नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते इति द्वाविंशतितमं दशकम् अजामिलोपाख्यानम् अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् कृताश्रमी गुरोर्गिराकाननमेत्य दृष्टवान् त्रिदुष्टशीलान् कुलटां मदाकुलाम् स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ भवन्नामयुते सुते रतिम् समृत्युकाले यमराज किङ्करा भयङ्करा स्त्रीनभिलक्षयन् भिया पुरा मनात्वस्मृतिवासन बलात् जुहावनारायण नामकं सुतम् दुराशयस्यापि तदात्मनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरो विपेतुर्भवदीय पार्षदात् चतुर्भुजा पीत पटा मनोरमाः अमुं च सम्भाष्य विकर्षतो भटान् विमुञ्चतेत्यारुरुदुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलं न्यवेदयन्
भवन्तु पापानि कदन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिता न निष्कृतिः किं विदिता भवादृशा इति प्रभो त्वत्पुरुषावभाषिरे स्मृतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्ति सेवातु निकृन्ति द्वैत् इति प्रभो त्वत्पुरुषावभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृति कृता यदग्रहीन्नाम भयाकुलो हरे इति प्रभो त्वत्पुरुषावभाषिरे नृणाम बुद्ध्यापि मुकुन्द कीर्तनं दहत्य भौभोन्महिमास्य धातृजः यदाग्निरेधांसि यथौषधं कदा इति प्रभो त्वत्पुरुषावभाषिरे इतिरितिर्याम्या भटैरपाश्रुते भवद्भटानां च गणे तिरोहिते भवस्मृतिं च कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसो स्वकिं करावेदन सिङ्कितो यमत्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिक्षदुःखकैः सदैव वातालयनाथ पाहि माम् इति श्रीमन्नारायणेति द्वाविंशतितमं दशकं समाप्तम् अजामिलोपाख्यानं नाम अद त्रयोविंशतितमं दशकं दक्षचरितम् चित्रकेतूपाख्यानं च दक्षचरितं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन्न परो हि दक्षः तत्सेवनो व्यदितसर्गविवृद्धिकामः आविर्बभूविध तदा लसदष्टबाहुः तस्मै वरं ददिथताञ्च वधूमसिक्रीम् तस्मात्यजास्त्वयुत्तमी स पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापु नैकत्र वाशवृषये समुमौ च शापम् भक्तोत्तमस्त्वनृषिरनुग्रहमेव मेने षष्ट्या ततो दुहितद्रुभिशस्सृजतः कुलोकान् दौहित्रसूनुरततस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्सूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसप्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैरमुष्यदवसस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चन विधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सहिता सहि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा
रूपेण बद्धनुतु सिद्धगणावृतेन प्रादुर्भवन्न चिरतोऽनुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथा त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षम् वर्षाणि हर्षलमना भुवनेषु कामम् सङ्गापयन् गुणगणम् तव सुन्दरीभिः सङ्गातिरेकरहितो ललितम् चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरोप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिम् तं शङ्करं परिग सन्नुमयाभिषेपे निःशम्भ्रमस्त्वयमयाचितशापमोक्ष पुत्रा वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधिः भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य गतः पदन्ते तत्सेवनेन दितिरन्ध्रवध्योद्यतापि तान् प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि सुभदैव भवन्निषेवा तत्तादृशस्त्वमव मां पवनालये स इति श्रीमन्नारायणीये इति त्रयोविंशतितमं दशकं समाप्तम् चित्रकेतूपाख्यानं चेति दक्षचरितं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते।